ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शांति शांति शांतिः। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। पूर्वमन्त्रस्य एकवारम् उच्चारणं कुर्मः। विंशतितमः श्लोकः। मन्त्रः अणोरणीयान् महतो महीयान् अणोरणीयान् महतो महीयान् आत्मास्य जन्तोर्निहितो गुहायाम् क्रतुः पश्यति वीतशोको धातु प्रसादान् महिमानमात्मनः अत्र एतस्मिन् प्रकरणे यदा आत्मज्ञानं प्राप्नोति तदा सः शोकादिभिः मुक्तः भवति। वीतशोकः अर्थात शोकादयः तस्य निर्गताः भवन्ति। एतत् सर्वं यदुक्तम् अत्र अस्माकं मनसि वारं वारम् एषः संशयः भवति। एतमेव आत्मानं स्वरूपतः अयमहम् अस्मि अथवा अयम् अथवा एषः अयम् अस्ति इति एतेन विज्ञानेन शोकात्ययः भवति।
अर्थात सर्वशोकेभ्यः सः विनिर्मुक्तः भवति। एवं एष आत्मा यस्य स्वरूपबोधेन शोकादिभिः मुक्तिः लभ्यते, तस्य स्वरूप विषये इतोपि किमपि यथा स्पष्टं भवेत् तथा ज्ञातुम् अस्माकं मनसि संशयाः भवन्ति। संशयाः भवन्ति इत्युक्ते जिज्ञासाः भवन्ति। यतः एतावत् श्रुत्वा अपि इतोपि यावती संतुष्टिः स्वात्मविषये भवितव्या भवति, तावती संतुष्टिः तु इतोपि न लब्धा एव। अतः केन प्रकारेण शोकात्ययः भवति इति पुनः यमराजः अग्रिममन्त्रद्वारा सूचयति। तत्र आत्मनः स्वरूपं किम् इति, मूलरूपं किम् इति, पुनः कथं जगति व्यवहाररूपमपि अस्ति, एतस्मिन् जगति अस्माकं प्राप्त उपाधिः तत्र विद्यमानः अपि स्वरूपतयः कथं भवति, किं स्वरूपं तस्य इति एतेन मन्त्रेण निर्दिशति आचार्यः। एकवारं मन्त्रं पश्यामः। आसीनो दूरं व्रजति आसीनो दूरं दूरं व्रजति शयानो याति सर्वतः शयानो याति सर्वतः कस्तं मदामदं देवं कस्मदामदं देवं मदन्यो ज्ञातुमर्हति। मदन्यो ज्ञातुमर्हति। आसीनो दूरं व्रजति शयानो याति सर्वतः कस्तं मदामदं देवं मदन्यो ज्ञातुमर्हति। एतं मन्त्रं वयं दृष्टवन्तः किल? आं महोदय, आं वयम् अग्रिममन्त्रं पश्यामः। आम्। अशरीरं शरीरेषु शरीरं शरीरेषु अनवस्थेष्वस्थितम् अनवस्थेष्वस्थितं महान्तं विभुमात्मानं महान्तं विभुमात्मानं मत्वा धीरो न शोचति। मत्वा धीरो न शोचति। शरीरं शरीरेषु अनवस्थेष्वस्थितं महान्तं विभुमात्मानं मत्वा धीरो न शोचति। अशरीरं शरीरेषु अनवस्थेषु अवस्थितं महान्तं विभुम आत्मानं मत्वा धीरः न शोचति इति पदक्रमः। अन्वयं पश्यामः।
अनवस्थेषु शरीरेषु अवस्थितम् अशरीरम्, अथवा द्वयमपि विभज्य कर्तुं शक्यते। शरीरेषु अशरीरम्, अनवस्थेषु अवस्थेषु अनवस्थेषु अवस्थितम्। अनवस्थेषु अर्थात विनाशशीलेषु, अनवस्थेषु अवस्थितम् एवमपि अन्वयं कर्तुं शक्नुमः। विदाति महान्तं विभुम् आत्मानं मत्वा धीरः न शोचति इति अन्वयक्रमः। एकैकं पदं पश्यामः। अनवस्थेषु, अनवस्थेषु इत्युक्ते अनित्येषु, येषां स्थितिः न भवति तेषु। शरीरेषु स्पष्टमस्ति, उपाधिषु देहेषु अस्माकं सर्वेषां देहादयः सर्वोपाधिषु। अवस्थितम्, अवस्थितम् इत्युक्ते तत्र स्थितं वर्तमानं। तात्पर्यार्थः भवति नित्यम् इति। अशरीरम्, अशरीरम् अर्थात् शरीररहितम् अथवा अविकृतम्, यस्य विकारः नास्ति। महान्तम्, महान्तम् इत्युक्ते महत् व्यापकम्। विभुम् अर्थात व्यापकम्। आत्मानम्, आत्मानम् अर्थात प्रत्यक्ष स्वरूपम्, चैतन्य रूपम्, स्वम् स्वीयम् इति। मत्वा, मत्वा इत्युक्ते बुद्ध्वा ज्ञात्वा। धीरः धीमान् न शोचति अर्थात शोकमुक्तः भवति इत्यर्थः। सामान्यम् अर्थम् एकवारं दृष्ट्वा अनन्तरं भाष्यं पश्यामः। अनवस्थेषु शरीरेषु अर्थात सर्वेषाम् उपाधयः शरीराणि कीदृशानि सन्ति? उत्पद्यते नश्यते। अतः यस्य वस्तुनः पदार्थस्य नाशः भवति तत्सर्वमपि नश्वरम् अर्थात देहः नश्वरः अस्ति। एवं नश्वरेषु देहेषु वयं किं वदामः? प्रतिदेहम् आत्मा इति वदामः। प्रतिदेहम् आत्मा इत्युक्ते उपाधिम् अधिकृत्य अहम् इति व्यवहारं करोमि। सर्वेपि स्वस्वव्यवहारं स्वस्वनाम्ना स्व उपाधिदृष्ट्या एव कुर्वन्ति। अतः तेषां सर्वेषाम् अस्माकम् आत्मा सुपरिचितः एव। अतः आत्मा इति यदा उच्यते, अहम् इति यदा उच्यते, तदा प्रतिदेहं देहः यदा नश्यति तर्हि आत्मा अपि नश्यति इति अस्ति वा? शास्त्राणि अस्माकम् उपनिषत् शास्त्रं वेदमाता श्रुतिः निरन्तरं बोधयन्ती अस्ति। आत्मा तु नित्यः अस्ति। देहस्य विनाशः भवति। यदा देहस्य विनाशः भवति आत्मनः विनाशः न भवति।
तर्हि प्रतिदेहं विद्यमानः अयम् आत्मा यदि देहरूपेण अस्ति तर्हि देहस्य नाशः, विद्यमानः अस्ति देहरूपेण नास्ति अतः अशरीरम्। अयं चैतन्यम् अयम् आत्मा शरीररहितमस्ति। कुत्र? विनाशशीलेषु सर्वेषु देहेषु शरीरेषु उपाधिषु अयं स्वयं कथमस्ति? अविनाशी अवस्थितम्, अविनाशी रूपेण स्थितः अस्ति। अर्थात उपाधिनाशः भवति, उपाधिजन्म भवति, चयापचयत्वं, वृद्धिः क्षयः, यत्किमपि अधिकं न्यूनं सर्वेपि विकाराः देहे उत्पन्ने सति एते सर्वेपि विकाराः तत्र तिष्ठन्ति। तेन अन्तिमः विकारः अस्ति देहस्य नाशः, देहः अपि नष्टः भवति। तेषु देहेषु उपाधिषु अयं चैतन्यघन परमात्मा आत्मा विद्यमानः अस्ति, परन्तु तत्तद्देह रूपेण नास्ति। तत्तद्देह रूपेण नास्ति इत्युक्ते तस्मिन् परमात्मनि एव ते देहाः वर्तन्ते इत्यर्थः। अतः उच्यते एतस्य संपूर्णस्य जगतः अर्थात उपाधिरूप जगतः स्थितिः कुत्र वर्तते? परमात्मनि। अतः परमात्मा एव एतस्य जगतः अधिष्ठानमस्ति। देहः अपि जगत् एव, जगदांशः जगत् एव, भौतिकमेव। अतः एतत् सर्वं यत् भूत भौतिकं तस्य अधिष्ठानं परमात्मा। जड़रूपेण वा जगत् अथवा जगति यत् किमपि विद्यमानं चेतन रूपेण चैतन्य रूपेण यद् दृश्यते तदपि। अतः सर्वेपि जीवाः चेतनाः, तेषां सर्वेषां एकैकः उपाधिः वर्तते। प्रति उपाधिम् इत्युक्ते प्रति देहं किमपि एकं भिन्न भिन्नं स्वरूपं सर्वेषाम् अस्ति, स्थावरं वा जंगमं वा। अतः तत्र सर्वत्र सर्वेषाम् अधिष्ठानं यदस्ति तत्तु ब्रह्म परमात्मा एव अस्ति। तस्मिन् ब्रह्म परमात्मनि सर्वेषामपि जीवानां प्रतीतिः अस्ति देहरूपेण। देहः तत्र दृश्यते, परन्तु परमात्मा यद्यपि उपाधि दृष्ट्या देहरूपेण सर्वत्र प्रतीयते, अतः जीवः अयम् एषः सः इति वयं व्यवहारं कुर्मः, अहं वा इति व्यवहारं कुर्मः। अतः वास्तविकतया पश्यामः तर्हि केवलं देहः एव उत्पद्यते, देहस्य एव विनाशः अस्ति। परमात्मनः न तु उपस्थितिः इत्युक्ते जन्म परमात्मनः उपस्थितौ सर्वदा उपस्थितिः, अर्थात न तु परमात्मनः तथा देहेन सह जन्म न च परमात्मनः मरणम्। अतः यद्यपि अहम् इति यदा व्यवहरामि तदा मम एषः देहः एतस्मिन् देहे आत्मा इति उच्यते चेदपि देहः समाप्तः चेत् आत्मा समाप्तः न भवति। शब्ददृष्ट्या वाक्यदृष्ट्या व्यवहारदृष्ट्या तथा उच्यते। एतमेव अंशं दर्शयितुम् अत्र किमुक्तम्? अनवस्थेषु शरीरेषु अशरीरम् अवस्थितम्।
अर्थात नश्वरेषु देहेषु अयम अविनाशी आत्मा वर्तते इत्यर्थः। एतम अविनाशिनम अव्ययम आत्मानं बोद्धुमेव अस्माकं प्रयासः। बोद्धुमेव नचिकेतसः प्रश्नः। तद्बोधयितुमेव यमराजः प्रयतते। श्रुतिः उपनिषत् माता तदेव बोधयति। तत् बुद्ध्वा तस्य फलं किम् इति दर्शयति अग्रिम वाक्य द्वारा। महान्तं विभुम् आत्मानं मत्वा, मत्वा अर्थात बुद्ध्वा ज्ञात्वा, तम महान्तं सर्वव्यापकं विभुम् आत्मानं मत्वा न शोचति। कः? धीरः साधकः शोकमोह रहितः भवति, शोकादिभिः निवृत्तः भवति इत्यर्थः। एकवारं भाष्यं पश्यामः। अशरीरम् अशरीरं तेन रूपेण आकाशकल्पः आत्मा स्वेन रूपेण आत्मा तम् अशरीरम् तम अशरीरम शरीरं शरीरेषु शरीरेषु देवपितृमनुष्यादि शरीरेषु शरीरेषु अनवस्थेषु अवस्थेषु अवस्थितिरहितेषु अवस्थितेषु अनित्येषु अनित्येषु अवस्थितम् अवस्थितं नित्यम् अविकृतम् इत्येतत्। नित्यम एतं महान्तम् महान्तं महत्त्वस्य आपेक्षिकत्वाशङ्कायाम् महत्त्वस्य अपेक्षिकत्वाशङ्काया आह विभुं व्यापिनम् आत्मानं अशरीरम् अर्थात स्वेन रूपेण आकाशकल्पः आत्मा। यथा अस्माकं सर्वेषां देहः वर्तते, अयं देहः स्थूलः। एतस्मिन् देहे विद्यमानः आत्मा न तथा। कीदृशः? अर्थात आकाशकल्पः, आकाश इव। यथा आकाशमः सूक्ष्मः, आकाशः सूक्ष्मः। आकाश अपेक्षया अपि चैतन्यम् आत्मा सूक्ष्मः। इत्युक्ते आकाश अपेक्षया अपि अधिकः सूक्ष्मः चेत् सुसूक्ष्मः इति पदप्रयोगः क्रियते। सुसूक्ष्मः अयम् आत्मा यथा आकाशः अस्ति। घटः, गृहं, मठः, कमण्डलुः, भिन्न भिन्न वस्तु अधिकृत्य वयं किं वदामः? घटाकाशः, मठाकाशः, करकाकाशः, गृहाकाशः इत्यादि। इत्युक्ते घटे विद्यमानम् आकाशम् अधिकृत्य वदामः घटाकाशः। घटः उत्पद्यते, घटः भग्नः नश्यति, नाशं प्राप्नोति, नश्यते। तदा घटाकाशः अपि नष्टः भवति वा?
घटाकाशस्य नाशः नास्ति, वस्तुतः आकाशः एव घट उपाधिं स्वीकृत्य घटाकाशः इति व्यवह्रियते। तथैव विभुः अयमात्मा परमात्मा सर्वव्यापकः। एतस्मिन् सर्वव्यापके परमात्मनि अस्माकम् एकैकम् उपाधिं स्वीकृत्य तत्र व्यवह्रियते। अतः यथा घटे नष्टे सति घटाकाशः न नश्यति, तथैव उपाधिनाशे सति आत्मा चैतन्यं तस्य नाशः न संभवति इति दर्शयितुम् अत्र किमुक्तं? स्वेन रूपेण आकाशकल्पः आत्मा। आत्मा स्वरूपतः स्वरूपेण आकाश इव। आकाश इव इत्युक्ते यथा आकाशः सूक्ष्मः सर्वव्यापकः, तस्मिन् एव उपाधिमधिकृत्य घटाकाशादिवद् व्यवहारः क्रियते, तथैव अयमात्मा अपि। अतः अयमात्मा तम आत्मानं किमत्र उच्यते? अशरीरम्। अत्र सर्वत्र द्वितीयान्तम् अस्ति। किमर्थं? कारणं महान्तम् आत्मानं मत्वा। तत्र तेन सह अन्वयः अस्ति। एतस्मात् कारणात् सर्वत्र द्वितीया अस्ति। अशरीरम्, अनवस्थितं, महान्तम् इति विशेषणमस्ति। तस्य आत्मनः विशेषणानि सन्ति। आत्मानम्। अतः तदेव विभक्तिम् आनेतुम् अत्र किमुक्तं? तम् अशरीरम्। अर्थात् स्वेन रूपेण आकाशकल्पः आत्मा इति तम् आत्मानम् अशरीरं मत्वा इति अन्वयः तेन सह। शरीरेषु, शरीरेषु अर्थात् सर्वलोकेषु यावन्ति अपि शरीराणि सन्ति। मर्त्यलोके अस्माकं लोके अपि कति शरीराणि सन्ति? मनुष्यदेहः, मनुष्येषु स्त्रीदेहः, पुरुषदेहः, तथैव पशुदेहः, कीटपतंगानां देहाः, प्राणिनां देहाः, वृक्षादीनामपि देहाः। केवलम् एतस्मिन् लोके एव कतिविध देहाः। तथैव अन्यलोकेषु अपि यत्र कुत्रापि देहाः सन्ति, ते सर्वेपि देहाः। तान् देहान् अधिकृत्य अत्र उच्यते देवपितृमनुष्यादि। अर्थात् देवदेहाः, देवशरीरम्, पितृशरीरम् अर्थात् पितृलोके वर्तमानाः ये पितरः सन्ति, तेषां पितृशरीरम्। मनुष्यादि, मनुष्याणां, सर्वमनुष्याणाम् अपि शरीरम्। देवलोके पितृलोके इति उक्तं चेत् अन्ये ये केऽपि लोकाः सन्ति, यथा नागलोकः, पाताललोकः, दैत्यलोकः, असुरलोकः इत्यादि लोकानां व्यवहारः क्रियते। तेषु तेषु सर्वेषु लोकेषु यत्र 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 इत्युक्ते प्रजापति ब्रह्मातः आरभ्य समग्र क्षुद्र जीव जंतु पर्यन्तं सर्वमपि इति गणनीयम् आदिपदेन। तेषु सर्वेषु शरीरेषु तानि सर्वाणि शरीराणि कीदृशानि सन्ति? अनवस्थानि सन्ति। अनवस्थानि अर्थात् न स्थितिः श्वः वर्तते इति। तेषां श्वः स्थितिः न भविष्यति इत्युक्ते नाशं प्राप्स्यन्ति। एते सर्वेपि देहाः नाशवन्तः सन्ति। अतः तेषु अनवस्थेषु नश्यमानेषु तेषु शरीरेषु देहेषु अयम् आत्मा कथमस्ति? तस्य आत्मनः इत्युक्ते अनवस्थः इति। अवस्था इत्युक्ते अवस्थिति, अनवस्था नाम अवस्थितिरहितः इति पदार्थः दत्तः अत्र। अवस्थितिरहितेषु
अनित्येषु तत्सर्वम् अनित्यं तेषु अनित्येषु अवस्थितम् अर्थात देहः अस्ति अवस्थितः आत्मा देहः नास्ति अवस्थितः आत्मा आत्मा तु सदा सर्वदा वर्तते एव देहः अस्ति अवस्थितः आत्मा इति एतस्य किञ्चित् स्पष्टं बोधं वयं चिन्तयामः स्थूलदेहः इति अस्माकम् अत्र दृश्यते स्थूलदेहस्य उत्पत्तिः स्थूलदेहस्य नाशः एतत्तु सर्वेषां कृते अनुभूतविषयः अस्ति अतः एतस्मिन् स्थूलदेहे विद्यमानः अयमात्मा अवस्थितः अयमात्मा स्थूलदेहस्य नाशे सति अयमात्मा न नश्यते पुनः स्थूलदेहनाशः यदा अभवत् अथवा भवति तदा सूक्ष्मदेहः तु वर्तते सूक्ष्मदेहे आत्मनः उपस्थितिः अस्ति वा नास्ति सूक्ष्मदेहे अपि आत्मनः उपस्थितिः अस्ति आत्मा तु सदा सर्वदा सर्वत्र सर्वपदार्थेषु नित्यम् एकतानतया अस्ति अतः सूक्ष्मदेहे विद्यमानः अयम् आत्मा सूक्ष्मदेह समाप्ति अपि भवितुम् अर्हति कदा ज्ञानेन यदा आत्मज्ञानं भवति अविद्याग्रन्थिनाशः भवति अविद्याकामकर्मनाशः भवति ग्रन्थिभेदः भवति तदा सूक्ष्मदेहः अपि अर्थात सूक्ष्मदेहस्य एकैकः अपि अंशः स्वस्वकारणे लयं प्राप्नोति सूक्ष्मदेहः अपि नश्यति गच्छति तदानीमपि आत्मा परमात्म चैतन्यं तस्य नाशः तदानीमपि नास्ति अतः अत्र स्थूल सूक्ष्मादि देहः इति देहपदेन स्थूल सूक्ष्मादि सर्वदेहानामपि गणना अस्माभिः करणीया एवं अयम् आत्मा एतत् अर्थात अनित्येषु शरीरेषु विद्यमानः अवस्थितः अयम् आत्मा इत्युक्ते नित्यम् अविकृतः कदापि एतस्य आत्मनः विकारः न भवति देहस्य विकारः न भवति देहः बालदेहः शिशुदेहः अनन्तरं तरुणदेहः युवदेहः वृद्धदेहः देहस्य विकाराः सन्ति बहवः बहुविधविकाराः एवं देहस्य विकारः अस्ति चेदपि एतस्य आत्मनः विकारः नास्त्येव अविकृतः अयम् आत्मा एतम् अवस्थितम् अविकृत नित्यम् अविकृतम् आत्मानं मत्वा इति अन्वयः तेन सह महान्तम् महान्तम् इति उच्यते महान्तं महत्वस्य आपेक्षिकत्व शंकायां विभुम् इति उक्तम् अन्यथा केवलं महान्तं वदति चेत् अपि पर्याप्तमस्ति परन्तु महान्तं किमर्थं महान्तम् इत्युक्ते महत् महत् इत्युक्ते कियत् महत् बहु बृहत् बहु महत् अस्माकं सर्वेषां बुद्धौ महत् इति यदा भवति कश्चन बालः एकं पुरातनं वृक्षं पश्यति महत् वृक्षः इति महदस्ति बृहदस्ति बहु बृहत् बहु महत् इति महानयं वृक्ष इति उच्यते कश्चन एकं टावर् किमपि दृष्ट्वा तत्रापि महत् पदस्य प्रयोगं करोति बहु दीर्घ बहु उन्नतः महत् इति ततोपि महत् किमपि भवितुम् अर्हति वा भवितुम् अर्हति अतः महत् इति कथने सति महत् इति वाक्य प्रयोगेन सर्वेषां बुद्धौ किं भवति कश्चन एकः आकारः उद्भवति बहु महत् इति
अतः आपेक्षिकदृष्ट्या सापेक्षतायां किमपि एकं महत् अस्ति ततोपि महत् एकम् अन्यत् भवितुमर्हति। एवं किम् आत्मनः यत् महत्त्वमस्ति तदपेक्षया अन्यः अपि कश्चन महत् भवितुमर्हति, तर्हि किम् अन्यः अपि आत्मा इति? एवं संशयः न भवेत् मा भूत्। तदर्थं महत्त्वस्य आपेक्षिकत्व शङ्कायाम् अथवा आपेक्षिकत्व आशङ्कायां कथमपि वक्तुं शक्यते। आह भगवान् वदति, माता वेदमाता श्रुतिः वदति किं? विभुम्। विभुम् इत्युक्ते व्यापिनम्। एतं विभुम् आत्मानं व्यापिनम् आत्मानं मत्वा इति तेन सह सम्बन्धः। आत्मग्रहणम् आत्मग्रहणम् आत्मग्रहणं स्वतः अनन्यत्व प्रदर्शनार्थम् स्वतः अनन्यत्वप्रदर्शनार्थं प्रदर्शनार्थम् आत्मशब्दः प्रत्यगात्मविषयः एव मुख्यः। आत्मशब्दः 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 प्रत्यगात्मविषय एव मुख्यः तम् ईदृशम् आत्मानं मत्वा तम् ईदृशम् आत्मानं मत्वा अयमहम् इति धीरः धीमान् अयमहमिति धीरः धीमान् न शोचति। न न शोचति शोचति शोचति। न हि एवं विधस्य आत्मविदः शोकोपपत्तिः। न न हि हि एवं एवं उपपत्तिः आत्मग्रहणम् अत्र विभुम् आत्मानं मत्वा आत्मा इति पदप्रयोगः अस्ति। आत्मग्रहणं स्वतः अनन्यत्व प्रदर्शनार्थमस्ति। अन्यथा महान्तं विभुम् इति वदति, तर्हि महान्तं विभुं ब्रह्म चैतन्यम् इति किमपि वक्तुं शक्यते, पदप्रयोगः शक्यते। परन्तु महान्तं विभुं चैतन्यं ब्रह्म इति किमपि वदति चेत् मनसि किं भवति? ब्रह्म इति वयम् उपरि पश्यामः। ब्रह्म ईश्वरः कुत्र अस्ति? उपरि अस्ति। सर्वेपि तथैव कुर्वन्ति किल? ईश्वरः कुत्र? उपरि। ईश्वरः सर्वत्र अस्ति चेत् उपरि कथम् उच्यते? कारणं स्वर्गलोकः उपरि अस्ति, अतः एवं स्वर्गलोके स्वर्गलोकतः अपि उपरि ब्रह्मलोकः, अतः ईश्वरः वैकुण्ठलोकः इत्यादि धिया उपाधिम् अधिकृत्य एवं निर्दिश्यते। वस्तुतया अयं परमात्मा ईश्वरः ब्रह्म सर्वत्र अस्ति। तदेव यत् सर्वत्र परमात्मा अस्ति तदेव अत्र जीवोपाधिं स्वीकृत्य ईश्वरोपाधिं स्वीकृत्य यदा ईश्वरः उच्यते तदेव परमात्मा, तदा जीवोपाधिं स्वीकृत्य जीवः उच्यते। सैव परमात्मा सह एव। अतः आत्मा इति पदस्य प्रयोगः यदि न क्रियते, अत्र अन्य पद प्रयोगः क्रियते चेत् कश्चन अन्यः ईश्वरः इति बोधः भवति। अतः तदपेक्षया अत्र किमस्ति? आत्मा इत्युक्ते ईश्वरः अथवा परमात्मा ब्रह्म चैतन्यं यदुच्यते तदेव आत्मा, तदेव अहम् इति अनन्यत्व बोधार्थम्। अतः यथा आत्मा इति पदस्य प्रयोगं वयं स्वस्य कृते कुर्मः, अतः स्वस्मात् अनन्यत्वं दर्शयितुं तत्र आत्मा पदप्रयोगः कृतः इति उच्यते। आत्मग्रहणं स्वतः अनन्यत्व प्रदर्शनार्थम्, अर्थात जीव ब्रह्म ऐक्यं दर्शयितुम्। अहं पूर्वमपि उक्तवान् आसम्, आत्मा इत्युक्ते
स्मर्यते? चैतन्यम। हाँ, आत्मा इत्युक्ते चैतन्यम, चैतन्यम इत्युक्ते ब्रह्म, अर्थात आत्मा इत्युक्ते चैतन्यम इत्युक्ते ब्रह्म इत्युक्ते ब्रह्म भिन्नम आत्मा भिन्नम वा इति भिन्नः वा इति नैव, एकमेव उपाधि दृष्ट्या एवं व्यवह्रियते। अतः आत्मा नाम चैतन्यम इति अनन्य बोधाय अत्र आत्मपद प्रयोगः कृतः अस्ति। आत्मग्रहणम् आत्मशब्दः प्रत्यगात्म विषयः एव। आत्मशब्दः इत्युक्ते प्रत्यगात्म विषयः एव, प्रत्यगात्मा एव, प्रत्यगात्म विषयः एव मुख्यः। आत्मानं मत्वा यदा उच्यते, आत्मानं ज्ञात्वा अवगम्य यदा उच्यते, तदा आत्मानं ज्ञात्वा इत्युक्ते अहं कस्य ज्ञानं प्राप्तुं प्रयासं करोमि, मम एव ज्ञानं प्राप्तुं प्रयासं करोमि। अतः आत्मा इति उक्ते सति कः प्रत्यगात्मा एव, मम एव प्रत्यक्तत्वं, ममेव प्रत्यगात्मा इति प्रत्यगात्म विषयः एव मुख्यः इति तात्पर्यम्। ईदृशम् आत्मानम्, ईदृशम् आत्मानम् इत्युक्ते शरीरेषु अशरीरम्, अनवस्थेषु अवस्थितं, महान्तं विभुम् ईदृशम् आत्मानं मत्वा। ईदृशम् एतस्य अर्थः अशरीरत्वादि विशेषणकं यदात्मानम् उच्यते तदात्मानं मत्वा। मत्वा इत्युक्ते किम्? अयमहम् इति, अयम् अहम्, अहमेव इति एवं रूपेण मत्वा। धीमान्, धीरः, साधकः, मुमुक्षुः, अहं, भवान्, भवती इत्यर्थः। न शोचति, अर्थात शोकमोह मुक्तः भवति। न हि एवं विधस्य आत्मविदः शोकोपपत्तिः। भगवान् भाष्यकारः सूचयति एवं विधस्य, एतादृशः यः आत्मविदः अस्ति, आत्मज्ञाता अस्ति, एवं यः आत्मानं अवगच्छति, येन आत्मा अवबुध्यते, सः पुनः, अर्थात तादृशः एषः आत्मवित्, एतस्य आत्मविदः शोकोपपत्तिः नैव संभवति। कथं संभवेत्? अहम् इति मम स्वरूपबोधः यदा अस्ति, अहम् इत्यस्य, तदा स्वरूपतः अहं देहस्य समाप्ति भविष्यति। देहस्य समाप्तौ सति अहमपि समाप्ता भविष्यामि इति अस्ति? नास्ति। मम स्वरूपबोधः चेत् अरे रे अहं मरणं प्राप्स्यामि इति पदप्रयोगः एव न संभवति। देहः मरणं प्राप्स्यति, देहस्य नाशः भविष्यति, न तु मम। एवं चेत् अहं वृद्धः इति संभवति? कः वृद्धः? देहे वार्धक्यं, न तु मयि। अतः यं कमपि जनं स्वात्मानमपि पृच्छतु, देहः वृद्धः चेदपि व्यक्तिः स्वात्मानं कदापि वृद्धः इति न चिन्तयति। स्वयमेव प्रश्नं कृत्वा पृच्छतु। सः तु सदा सर्वदा युवा एव भवति, बालः अपि नास्ति। अतः कमपि बालं पृच्छतु, भवान् बालः इति, न अहं युवकः जातः, युवकः एव वदिष्यति। बालः अपि शीघ्रमेव युवा इत्येव चिन्तयति। युवा युवा अस्ति एव, वृद्धः अपि बालः इति न चिन्तयति, अथवा वृद्धः इत्यपि न चिन्तयति। सदा सर्वदा सर्वेषां मनसि सा भावना तिष्ठति। यतः
अयम आत्मा सदा सर्वदा रूपः एव अस्ति। एतस्य रूपभेदः न भवत्येव कदापि। अतः एवं विधः यः आत्मवित् अस्ति तस्य एवं विधस्य आत्मविदः शोकोपपत्तिः न संभवति, नहि एव नैव भवति इत्यर्थः। एवम् उक्तम्। यद्यपि स्मर्यते चेत् भगवद्गीतायामपि श्लोकः आगच्छति। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति। अस्ति भगवद्गीतायामपि भगवान् तत्रापि एतमेव भावं किञ्चित् शब्दभेदद्वारा निर्दिशति। यद्यपि दुर्विज्ञेयः अयमात्मा, देहादि विषयकं ज्ञानं तु संभवति, किंचित तर्क वितर्क द्वारा सूक्ष्म देह विषयकं ज्ञानमपि संभवति। मनः बुद्धिः इंद्रियाणि पुनः जागृत अवस्था स्वप्नावस्था सुषुप्त्यवस्था इत्यादि अवस्थानां विचारं कुर्मः। मन बुद्धि इत्यादीनां विचारं कुर्मः, इंद्रियाणां विचारं कुर्मः। एवं चेत सूक्ष्म देहस्यपि बोधः भवति। ततोपि सुसूक्ष्मं यत् आत्मचैतन्यम् अस्ति तस्य बोधः कथं संभवति? तस्य कृते तु न कश्चन अपि तादृशः यथा मन इत्यादि बुद्धि इत्यादि इंद्रियाणि इत्यादीनि सन्ति तादृशं न किमपि अस्ति, न कश्चनपि अंशः येन तस्य आत्मनः बोधः भवेत्। तथापि तस्य आत्मनः बोधाय वयं प्रयत्नरताः स्मः खलु। एवं चेत अयम् आत्मा सुविज्ञेयः तु नास्ति, न चेत एतावन्ति दिनानि न गच्छेयुः। एकं घटं दर्शयित्वा अयं घटः, लेखनीं दर्शयित्वा इयं लेखनी इति यदा वक्तुं शक्यते, इयं लेखनी एवं यदा वक्तुं शक्यते, एवं चेत् अयमात्मा इति वक्तुं शक्यते खलु, परन्तु न तथा संभवति। अतः तथा यथा लेखनी घटपटादि बोद्धुं सुविज्ञेयः, न तथा आत्मा बोद्धुं सुविज्ञेयः, परन्तु अविज्ञेयः अपि नास्ति, दुर्विज्ञेयः इति अस्ति। एवं चेत दुर्विज्ञेयः अयम् आत्मा यद्यपि अस्ति तथापि उपायेन सुविज्ञेयः एव भवति इति अग्रिम मंत्रस्य अत्र भगवान् भाष्यकारः संगतिं दर्शयति। अयमात्मा यद्यपि दुर्विज्ञेयः तदानीमपि आत्मानं कथम् अवगच्छामः, कथं प्राप्नुमः, तं सुविज्ञेयं कर्तुं कः उपायः इति निर्दिशति। आदौ संगतिं पश्यामः। यद्यपि दुर्विज्ञेयोऽयम् आत्मा, यद्यपि यद्यपि दुर्विज्ञेयो आत्मा, यद्यपि दुर्विज्ञेयः अयम् आत्मा, यद्यपि यद्यपि दुर्विज्ञेयः अयम् आत्मा, तथापि तथापि उपायेन सुविज्ञेयः एव इत्याह। उपायेन विज्ञेय एव इत्याह। यद्यपि दुर्विज्ञेयः अयम् आत्मा, यद्यपि अयम् आत्मा दुर्विज्ञेयः अस्ति, तथापि उपायेन उपायद्वारा सुविज्ञेयः एव, अर्थात एषः दुर्विज्ञेयः अपि आत्मा उपायेन पश्यामः चेत सुविज्ञेयः भवति इत्यर्थः। मंत्रं पश्यामः। नायमात्मा प्रवचनेन लभ्यः, नायमात्मा प्रवचनेन लभ्यः,
न मेधया न बहुना श्रुतेन न मे न मे दया न मेधया न बहुधा सुतेन यमेवैष वृणुते तेन लभ्यः यमेवैष मे यमेवैश्रवणुते तेन वैश्यवृणुतेन लभ्यः तस्यैष आत्मा विवृणुते तनुं स्वाम् तस्यैष तस्यैष आत्मा आत्मा विवृणुते विवृणुते तनुः तनुं स्वाम् स्वाम् नायमात्मा नायमात्मवचनेन वचनेन लभ्यः दया न मेधया न बहुना बहुधा श्रुतेन श्रुतेन यमेवैष वैश्रवणुते लभ्यः एष आत्मा तस्यैष आत्मा विवृणुते ते तनुः तनुं स्वाम् स्वाम् न अयम् आत्मा प्रवचनेन लभ्यः न मेधया न मेधया अर्थात न मेधया लभ्यः इति अन्वयक्रमः करणीयः न बहुना श्रुतेन न बहुना श्रुतेन लभ्यः इत्यर्थः एषः यम् एव वृणुते तेन लभ्यः एष आत्मा तस्य स्वां तनुं विवृणुते इति अन्वयक्रमः शब्दार्थं पश्यामः अयम् आत्मा इत्युक्ते प्रत्यक्तत्वं प्रत्यक्चेतयिता प्रवचनेन इत्युक्ते बहुविवरणेन बहुकथनेन भिन्न भिन्न विषय प्रकाशनेन इत्यर्थः न लभ्यः न लभ्यार्थात् न प्राप्यः न मेधया मेधा इत्युक्ते मेधाशक्ति अर्थात मेधाशक्त्या अपि न धारणबुद्ध्या अपि न लभ्यः इत्यर्थः धारणा बुद्धिः अथवा धारणा बुद्ध्या धारणया बुद्ध्या धारणबुद्ध्या मेधाशक्त्या वा इति न बहुना श्रुतेन श्रुतम् इत्युक्ते श्रवणं कृतम् इत्यर्थः अर्थात बहुश्रवणमपि न अत्यधिकश्रवणेन इत्यर्थः न बहुना श्रुतेन न अत्यधिकश्रवणेन लभ्यः इत्युक्ते प्राप्यः एषः अर्थात एषः साधकः मुमुक्षुः यम् एव इत्युक्ते यम् आत्मानम् इत्युक्ते स्वम् आत्मानं न तु अन्यस्य यम् आत्मानं यमेव अर्थात स्वात्मानमेव वृणुते अर्थात वर्णं करोति अथवा प्रार्थयते इत्यर्थः तेन एव अर्थात यह अयम साधकः इत्युक्ते यह अयम आत्मा स्वस्य आत्मनः वर्णनं करोति तेन एव आत्मना वरित्रा वर्णकर्त्रा तेन साधकेन वरित्रा साधकेन इत्युक्ते आत्मना येन आत्मना अयं निर्णयं करोति वर्णनं करोति तेनेव वरित्रा तेनेव आत्मना वरित्रा इत्यर्थः लभ्यः इत्युक्ते प्राप्यः ज्ञायते इत्यर्थः यतः बोधः इति विषयः अस्ति अतः ज्ञायते इत्यर्थः एष आत्मा इत्युक्ते अयमात्मा तस्य इत्युक्ते तस्य साधकस्य कीदृशस्य आप्तकामस्य
भाष्य वयं चर्चां कुर्मः। मुमुक्षोः इत्यर्थः। स्वां तनुम् इत्युक्ते स्वीय परमार्थ रूपम्। अयमात्मा स्वीय परमार्थ रूपम् तद्दर्शितुं स्वां तनुं विवृणुते। विवृणुते अर्थात प्रकाशयति। स्वात्मनः प्रकाशनं करोति, आत्मबोधः हि भवति इत्यर्थः। एकवारं सामान्यम् अर्थं पश्यामः। अयम् आत्मा इत्युक्ते यस्य आत्मनः विवरणं चर्चाम् अत्र इदानीं यमराजः कुर्वन्नस्ति, सः एव यमराजः वदन्नस्ति। अर्थात् उपनिषद वेदमाता श्रुतिः यमराज मुखेन किं निर्दिशति? अयम् आत्मा किमर्थं दुर्विज्ञेयः अस्ति? यतः जनाः किमपि किमपि कुर्वन्ति, एकैकं पैकेज स्वीकुर्वन्ति, बहुविध पुस्तकानि आनीय पठन्ति, लेखकाः लिखन्ति। लेखकाः यदि मुक्ताः सन्ति, जीवन मुक्ताः सन्ति, तर्हि तेषां लेखः निश्चयेन योग्यः भवितुमर्हति। परन्तु ते तु स्वयं संसारे बद्धाः अस्मान् मोक्षं पाठयन्ति चेत् किं पाठयेयुः? मुक्तेः किं ज्ञानं, मोक्षस्य किं ज्ञानं तेषाम्? आत्मनः किं ज्ञानं तेषां? तादृशाः कति सन्ति? कति प्रवचनकाराः, कति व्याख्याकाराः, व्याख्यानकाराः, कतिविधं तेषाम् एकैकं प्रकल्पं स्वीकृत्य, एकैकं पैकेज स्वीकृत्य कदाचित् कुण्डलिनी जागरणं कारयन्ति, कदाचित् यत्किमपि प्राप्तुम् इच्छति तत्, कदाचित् अन्यस्य उपरि कथं नियन्त्रणं प्राप्नुमः वशीकरणं पाठयन्ति, किमपि किमपि पाठयन्ति। तत्सर्वम् आध्यात्मिकम् इत्येव उच्यते। अतः किम् आध्यात्मिकम् इति ज्ञातुमपि इदानीं बहु क्लेशः भवति। आध्यात्मिकम् इत्युक्ते किं ज्ञातुं क्लेशः भवति, बोधयितुं महान् क्लेशः भवति। तादृशः एव श्रावयितारः सन्ति। अतः अयम् आत्मा प्रवचनेन, एतादृश प्रवचनेन न लभ्यः। हाँ, प्रवचनेन लभ्यः, परन्तु तादृश योग्येन प्रवचनेन निश्चयेन लभ्यः भवति। न मेधया इत्युक्ते धारणाशक्ति अस्ति, सर्वं स्मरति। सर्वं स्मरति इत्युक्ते अखिलं वेदं स्मरति। सामवेदी, यजुर्वेदी, ऋग्वेदी सर्वान् वेदमन्त्रान् स्मरति। कदाचित् किमपि पुरतः उच्यते चेत् अनुक्षणं स्मरति। शतावधानी इत्यादयः भवन्ति, शतं वाक्यानि, तदानीं प्रश्नान् वा स्मरन्ति। तादृशी स्मरणशक्ति अस्ति। सा स्मरणशक्ति वा मेधाशक्ति इति उच्यते। किमपि भगवद्गीतायाः 700 श्लोकाः मासाभ्यन्तरे स्मृत्वा श्रावयन्ति। कति शास्त्राणि कण्ठस्थितानि भवन्ति। सर्वमपि कण्ठस्थितं चेदपि किम् आवश्यकं? धनम् आवश्यकं। किम् आवश्यकम्? एतदावश्यकं, तदावश्यकम्। इत्युक्ते बहुधारणा द्वारा आत्मज्ञानं भवति इति नास्ति, आत्मा लभ्यते इति नास्ति। अर्थात् अस्माकं कृते, अहम् एतत् वाक्यं श्रुत्वा बहु आनन्दम् अनुभवामि। कारणं मम तु तादृशी धारणाशक्तिः नास्ति, तावती मेधाशक्तिः मम नास्ति। अतः मम कृते सन्तोषः भवति। इत्युक्ते अहमपि आत्मज्ञानं प्राप्तुं शक्नोमि इत्यर्थः। मम तावती मेधाशक्तिः नास्ति, परन्तु यद् आवश्यकं तत् धारयितुं शक्यते इत्यर्थः। अर्थात् बहुमेधया, बहुबुद्ध्या, बहुधारणाशक्त्या अपि अयम् आत्मा न लभ्यते, न बहुना श्रुतेन। अर्थात् सर्वत्र बहु शृणोति। बहु शृणोति इत्युक्ते किमपि आगतं श्रवणं करोति,
कस्यापि प्रवचनं श्रवणं करोति, कस्यापि व्याख्यानं श्रवणं करोति। इदानीं तु यूट्यूब् अनन्तरं किं किं ट्यूब् अस्ति, कुत्र कुत्र किं किम् आगच्छति सर्वं शृण्वन्तः सन्ति। बहूनि व्याख्यानानि सन्ति। निश्चयेन सर्वाणि व्याख्यानानि तथा इति न वदामि, परन्तु बहवः सन्ति, इत्युक्ते बहु आपणाः सन्ति, किमपि प्राप्तुं शक्यते। अतः तादृशेन बहुना श्रुतेन बहुश्रवणेन अपि अयम् आत्मा न लभ्यते। कथं लभ्यते? एतम् आत्मानं यः आत्मा इत्युक्ते साधकः यदि वर्णनं करोति, कस्य वर्णनं करोति? आत्मनः वर्णनं करोति। इत्युक्ते न बाह्य विषयाणां प्रत्यक् तत्त्वस्य वर्णनं करोति, सः एव प्राप्नोति। तस्य कृते अयम् आत्मा स्वस्य स्वरूपं प्रकाशयति, प्रकटयति, तस्य आत्मबोधः भवति। प्रक्रियायाः विषयः अस्ति। अर्थं भाष्यसहितम् अनन्तरं पश्यामः। प्रक्रियां वयं दृग्दृश्य विवेके अपि श्रोतुं शक्नुमः। आगामिनी कक्षा दृग्दृश्य विवेकस्य भविष्यति, तथा वयम् आरम्भं करिष्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवाद। पदसम ॐ शुभदिनं। बहुत धन्यवाद स्वामी जी। धन्यवाद स्वामी। स्वामी जी प्रणाम, कोटि कोटि प्रणाम। आगामी सोमवासरे आरभ्यते वा वर्गः? धन्यवाद स्वामी जी, प्रणाम। एवं वा? तस्मिन् दिने यजुरुपाकर्मा प्राप्तं वा?